ॐ श्रीविष्कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षीराभीतनयाच्युतः इन्दिरा पुण्डरी काक्षा रमागरुडवाहनः भार्गविशेषपर्यङ्को विशालाक्षी जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभु सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवारी अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरी शव्रीकान्ता सुरेश्वरः नारायणी ऋषि केश पद्महस्ता त्रिविक्रमः माधवी पद्मनाभैश्च स्वर्णवर्णानिरीश्वरः सती पिताम्बरः शान्ता वनमाली क्षमानघः जयप्र बलिध्वंसे वसुधा पुरुषोत्तमः जयप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमामुकुन्द सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याभिजा सुरपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावणि पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञ भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रियास्तोत्रकारः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां नारायणस्य च यः पठि प्रातरुत्थाय सर्वदा विजयी भवेत् ॐ श्रीविष्कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु चिराभीतनयाच्युतः इन्दिरा पुण्डरी काक्षा रमागरुडवाहनः भार्गविशेष विशालाक्षी जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभो सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवारी अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरी शव्रीकान्तासुरेश्वरः नारायणी ऋषि पद्महस्ता त्रिविक्रमः माधवी पद्मनाभैश्च स्वर्णवर्णानिरीश्वरः सती पिताम्बरः शान्ता वनमाली क्षमानघः जयप्र बलिध्वंसे वसुधा पुरुषोत्तमः जयप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमा मुकुन्द सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याभिजा माता सुरपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावणी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञ भोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रियास्तोत्रकारः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां नारायणस्य च यः पठित् प्रातरुत्थाय सर्वदा विजयी भवे ॐ श्रीविष्कमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षिराभीतनयाच्युतः इन्दिरा पुण्डरी काक्षा रमागरुडवाहनः भार्गविशेषपर्यङ्को विशालाक्षी जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवार्य अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरी शव्रीकान्तासुरेश्वरः नारायणी ऋषि केश पद्महस्ता त्रिविक्रमः माधवी पद्मनाभैश्च स्वर्णवर्णानिरीश्वरः सती पिताम्बरः शान्ता वनमाली क्षमानघः जयप्र बलिध्वंसे वसुधा पुरुषोत्तमः जयप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमामुकुन्द सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याभिजा माता सुरपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावणि पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञ भोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रियास्तोत्रकारः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महिश्वासो योगिनी योगवल्लभः जयप्रदा जयकर रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्ना नारायणस्य च यः पठित्रातरुत्थाय सर्वदा विजयी भवे Om Shri Vish Kamla Shanti. लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षिराभीतनयाच्युतः इन्दिरापुण्डरी काक्षा रमागरुडवाहनः भार्गविशेषपर्यङ्को विशालाक्षी जनार्दनः स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखिप्रभो सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवार्य अम्बिका मधुसूदनः नवी देवकी पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथ किरवाणी हलायुधः नित्या सत्यव्रतो गौरी शौरीकान्ता सुरेश्वरः नारायणी ऋषि केश पद्महस्ता त्रिविक्रमः माधवी पद्मनाभैश्च स्वर्णवर्णानिरीश्वरः सती शांता वनमाली क्षमानघः जयप्रदा बलिध्वंसे वसुधा पुरुषोत्तमः जयप्रदाखिलाधारो माया कांस महेश्वरी महादेवो परमा पुण्यविग्रहः रमामुकुन्द सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावणी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भ भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञ भोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रियास्तोत्रकारः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां नारायणस्य च यः पठित्रातरुत्थाय सर्वदा विजयी भवेत्